स्वप्रभुविज्ञप्तिः। कृपानाथ कृपाकाले किमित्यस्मानुपेक्षसे पदलग्रानार्तिमग्रान् दुष्टभग्रान् विशेषतः त्वदुपेक्षावशादेव कालकर्मादयो किलाः विदित्वा निर्बलानस्मान् पीडयन्ति क्षणे क्षणे येषां विराजते मूर्ध्नि प्रतियुष्मद्विदः सदा भवन्ति तेऽपि चेद्विना हीनता महती प्रभो मा विचारय चित्ते स्म दोषान् दीनदयानिधे सहजो दीनदोषस्तु निर्वत्यो भवतैव हि न साधनैस्त्वदीयाः स्मः किं त्वनुग्रहतस्तव साधनं वा फलं वापि केवलाचार्यसंश्रयः गृहदासेषु नैवास्ति गुणदोषविचारणं प्रभूनामुचितं कर्तुं यतस्तेषां मतिः प्रभुः कुसेवका भवत्येव न हि स्वामी तथाविधः अतो विधेयमखिलं स्वामित्वमवलोकय करं प्रार्थयेयुः कृपणाः पतिं हि त्ववाकिलेश्वरं दासाः स्वदुःखसन्तपावनन्यगतयो अतः यद्यनुचिता कर्तुं प्रार्थना सर्वकर्तरि स्वतस्तथापि कार्पण्यं दर्शयामो निजं हरे आचार्यं शरणं यातान् सदारातान् स्वतस्त्वया तद्वंश जातानधुना मोपेक्षा विषयान् कुरु इति श्री हरिदास विरचिता स्वप्रभुविज्ञप्तिः समाप्ता।